श्रीगुरुभ्यो नमः। हरिः ओम्। शुक्लाम्बरधरं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये। गुरुर्ब्रह्मा गुरुर्विष्णुः गुरुः साक्षात् महेश्वरः। गुरुः साक्षात् परब्रह्म तस्मै श्रीगुरवे नमः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारम्भं करिष्यामि सिद्धिर्भवतु मे सदा। ध्यानं पीताम्बरं करविराजितशङ्खचक्रकौमोदगी सरसिजं करुणासमुद्रं राधासहायमतिसुन्दरमन्दहासं वातालयेशमनिशं हृदि भावयामि। ॐ नमो भगवते वासुदेवाय। ॐ श्रीकृष्णाय परब्रह्मणे नमः। अथ श्रीमन्नारायणीयम् अष्टमं दशकं प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं च। एवं तावत् प्राकृतप्रक्षयान्ते ब्राह्मे कल्पे ह्यादिमे लब्धजन्मा ब्रह्मा भूयस्त्वत्त एवाप्यद्वेदान् सृष्टिं चक्रे पूर्वकल्पोपमानाम् सोऽयं चतुर्युगसहस्रमितान्यहानि तावन्मिताश्चरजनीर्बहुशो निनाय निद्रात्यसौ त्वयि निलीय समं स्वसृष्टैः नैमित्तिकप्रलयमाहुरतोऽस्य रात्रिम् अस्मादृशां पुनरहर्मुखकृत्य तुल्यां सृष्टिं करोत्यनुदिनं स भवत्प्रसादात् प्राग्ब्राह्मकल्पजनुषां च परायुषां तु सुप्तप्रबोधनसमास्थितदापि सृष्टिः पञ्चाशदब्दमधुना स्वयवोर्धरूपम् एकं परार्थमतिवृत्य हि वर्ततेऽसौ तत्रान्त्यरात्रिजनितान् कथयामि भूमन् पश्चाद्दिनावतरणे च भवद्विलासान् दिनावसानेऽध सरोजयोनिः सुषुप्तिकामस्त्वयि सन्निलल्ये जगन्ति च त्वज्जठरं समीयुः तदेदमेकार्णवमास तवैव वेशे भणिराजिशेषे जलैकशेषे भुवने स्म शेषे आनन्दसान्द्रानुभवस्वरूपः स्वयोगनिद्रा परिमुद्रितात्मा कालाख्यशक्तिं प्रलयावसाने प्रबोधयेत्यादिशता किलादौ त्वया प्रसुप्तं परिसुप्तशक्तिव्रजेन तत्राखिलजीवधाम्ना चतुर्युगाणां च सहस्रमेवं त्वयि प्रसुप्ते पुनरद्वितीये कालाख्यशक्तिः प्रथमप्रबुद्धा प्राबोधयत्वां किल विश्वनाथ विबुध्य च त्वं जलगर्भशायिन् विलोक्य लोकानखिलान् प्रलीनान् तेष्वेव सूक्ष्मात्मतया निजान्तस्थितेषु विश्वेषु ददाध दृष्टिम् ततस्त्वदीयादयिनाभिरन्ध्रात् उदञ्चितं किञ्चन दिव्यपद्मम् निलीननिःशेषपदार्थमाला संक्षेपरूपं मुकुलायमानम्
तदेतदम्भोरुहकुड्मलन्ते कलेबरात्तोयपधे प्ररूढम् बहिर्निरीतं परिदस्फुरद्भिः स्वधामभिर्ध्वान्तमलन्यकृन्तत सम्भुल्लपत्रे नितरां विचित्रे तस्मिन् भवद्वीर्यधृते सरोजे सपद्मजन्मा विधिराविरासीत् स्वयं प्रबुद्धाखिलवेदराशिः अस्मिन् परात्मन्ननुपाद्मकल्पे त्वमिद्धमुत्थापितपद्मयोनिः अनन्दभूमा मम रोगराशिं निरुन्धिवातालयवासविष्णु इति श्रीमन्नारायणीये प्रलयवर्णनं जगत्सृष्टिप्रकारवर्णनं चेति अष्टमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ नवमं दशकं जगत्सृष्टिवर्णनम् स्थितः स कमलोद्भवस्तव हि नाभिपङ्केरुहे कुतस्विदिदमम्बुधावुदितमित्यनालोकयन् तदीक्षणकुतूहलात् प्रदिदिशं विवृत्ताननः चतुर्वदनतामगाद्विगसदष्टदृष्ट्यम्बुजाम् महार्णवविघूर्णितं कमलमेव तत् केवलं विलोक्य तदुपाश्रयन् तव तनुन्तु नालोकयन् क एष कमलोदरे महति निस्सहायो ह्यहं कुतस्विदिदमम्बुजं समजनीति चिन्तामगात् अमुष्य हि सरोरुहः किमपि कारणं सम्भवेत् इति स्म कृतनिश्चयः स खलु नालरन्ध्राध्वना स्वयोगबलविद्यया समवरूढवान् प्रौढधीः त्वदीयमतिमोहनं न तु कलेबरं दृष्टवान् ततः सकलनालिका विवरमार्गगो मार्गयन् प्रयस्य शतवत्सरं किमपि नैव सन्दृष्टवान् निवृत्य कमलोदरे सुखनिषण्ण एकाग्रधीः समाधिबलमादधे भवदनुग्रहैकाग्रही शतेन परिवत्सरैर्दृढसमाधिबन्धोल्लसत् प्रबोधविशदीकृतः स खलु पद्मिनीसम्भवः अदृष्टचरमद्भुतं तव हि रूपमन्तर्दृशा व्यचष्टपरितुष्टधीर्भुजगभोगभागाश्रयम् किरीटमकुटोल्लसत्कटकहारकेयूरयुङ्मणिस्फुरिदमेखलं सुपरिवीतपीताम्बरम् कलायकुसुमप्रभङ्गलतलोल्लसत्कौस्तुभं वपुस्तदयि भावये कमलजन्मने दर्शितम् श्रुतिप्रकरदर्शितप्रचुरवैभव श्रीपते हरे जय जय प्रभो पदमुपैषि दिष्ट्यादृशोः कुरुष्व धियमाशु मे भुवननिर्मितौ कर्मधाम् इति द्रुहिणवर्णितस्वगुणबंहिमा पाहि माम् लभस्व भुवनत्रयीरचनदक्षतामक्षतां गृहाणमदनुग्रहं कुरु तपश्च भूयो विधे भवत्वखिलसाधनी मयि च भक्तिर्यत्युत्कटेत्युदीर्य गिरमादधा
मुदितचेतसंवेधसम् शतं कृततपास्ततः स खलु दिव्यसंवत्सरान् अवाप्य च तपोबलं मदिबलं च पूर्वाधिकम् उदीक्ष्य किल कम्पितं पयसि पङ्कजं वायुना भवद्बलविजृम्भितः पवनपादसी पीतवान् तवैव कृपया पुनः सरसिजेन तेनैव सह प्रकल्प्य भुवनत्रयीं प्रववृते प्रजानिर्मितौ तथाविधकृपाभरो गुरुमरुत्पुराधीश्वर त्वमाशु परिपाहि मां गुरुदयोक्षितैरीक्षितैः इति श्रीमन्नारायणीये जगत्सृष्टिवर्णनं नाम नवमं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते। अथ दशमं दशकं सृष्टिवैविध्यवर्णनम् वैकुण्ठवर्धितबलोधभवत्प्रसादात् अम्भोजयोनिरसृजत् किल जीवदेहान् स्थास्नूनि भूरुहमयानि तथातिरश्चाम् जातिं मनुष्यनिवहानपि देवभेदान् मिथ्याग्रहास्मि मतिरागविकोपभीतिः अज्ञानवृत्तिमिति पञ्चविधां सृष्ट्वा उद्दामतामसपदार्थविधानदूनः तेने त्वदीयचरणस्मरणौ विशुद्ध्यै तावत् ससर्ज मनसा सनकं सनन्दं भूयः सनातनमुनिं च सनत्कुमारम् ते सृष्टिकर्मणि तु ते न नियुज्यमानाः त्वत्पादभक्तिरसिका जगृहुर्नवाणीम् तावत् प्रकोपमुदितं प्रतिरुन्धतोऽस्य भ्रूमध्यतो जनिमृडो भवदेकदेशः नामानि मे कुरु पदानि च हाविरिञ्जेत्यादौ रुरोद किल तेन स रुद्रनामा एकादशाह्वयतया च विभिन्नरूपं रुद्रं विधाय दयिता वनिताश्च दत्त्वा तावन्त्यतत्त च पदानि भवत्प्रणुन्नः प्राह प्रजाविरचनाय च सादरन्तम् रुद्राभिसृष्टभयदाकृतिरुद्रसङ्घसम्पूर्यमाणभुवनत्रयभीतचेताः मा प्रजासृजतपश्चरमङ्गलायेत्याचष्टतं कमलभूर्भवदीरितात्मा तस्याधसर्गरसिकस्य मरीचिरत्रिः तत्राङ्गिराः क्रतुमुनिः पुलहः पुलस्त्यः अङ्गादजायत भृगुश्च वसिष्ठदक्षौ श्रीनारदश्च भगवन् भवदङ्घ्रिदासः धर्मादिकानभिसृजन्नधकर्मदञ्च वाणीं विधाय विधिरङ्गजसङ्कुलोऽभूत् त्वद्बोधितैः सनकदक्षमुखैस्तनूजैः उद्बोधितश्च विररामतमो विमुञ्जन् वेदान् पुराणनिवहानपि सर्वविद्याः कुर्वन्निजाननगणाच्चतुराननोऽसौ पुत्र
शास्त्रेषु तेषु विनिधाय ससर्गवृद्धिम् अप्राप्नुवंस्तव पदाम्बुजमाश्रितो भूत् जानन्नुपायमधदेहमजो विभज्य स्त्रीपुंसभावमभजन्मनु तद्वधूभ्याम् ताभ्यां च मानुषकुलानि विवर्धयंस्त्वं गोविन्दमारुतपुरेश निरुन्धिरोगान् इति श्रीमन्नारायणीये सृष्टिवैविध्यवर्णनं नाम दशमं दशकं समाप्तं। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ एकादशं दशकम् सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं च क्रमेण सर्गे परिवर्धमाने कदापि दिव्याः सनकादयस्ते भवद्विलोकाय विकुण्ठलोकं प्रपेदिरे मारुतमन्दिरेश मनोज्ञनैश्रेयसकाननाद्यैः अनेकवापी मणिमन्दिरैश्च अनूपमन्तं भवतो निकेतं मुनीश्वराः प्रापुरतीतकक्ष्याः भवद्दिदृक्षून् भवनौ विविक्षून् द्वास्थौ जयस्तान् विजयोऽप्यरुन्ध्वाम् तेषां च चित्ते पदमापकोपः सर्वं भवत्प्रेरणयैव भूमन् वैकुण्ठलोकानुचितप्रचेष्टौ कष्टौ युवान् दैत्यगतिं भजेतम् इति प्रशप्तौ भवदाश्रयौ तौ हरिस्मृतिर्नोस्त्विति नेमतुस्तान् तदेतदाज्ञाय भवानवाप्तः सहैव लक्ष्म्या बहिरम्बुजाक्ष खगेश्वरां सार्पितचारुबाहुः आनन्दयंस्तानभिराममूर्त्या प्रसाद्य स्तुवतो मुनीन्द्रान् अनन्यनाधावधपार्षदौ तौ संरम्भयोगेन भवैस्त्रिभिर्माम् उपेतमित्यातकृपन्यगादीः त्वदीयभृत्यावधकाश्यपातौ सुरारिवीरावुदितौ दितौ द्वौ सन्ध्यासमुत्पादनकष्टचेष्टौ यमौ च लोकस्य यमाविवान्यौ हिरण्यपूर्वः कशिपुः किलैकः परो हिरण्याक्ष इति प्रतीतः उभौ भवन्नाथमशेषलोकं रुषान्यरुन्धान्निजवासनान्धौ तयोर्हिरण्याक्षमहासुरेन्द्रः रणाय धावन्ननवाप्तवैरी भवत्प्रियाङ्क्ष्मां सलिले निमज्य चचार गर्वाद्विनदन् गदावान् ततो जलेशात् सदृशं भवन्तं निशम्य बभ्राम गवेषयं स्वां भक्तैकदृश्यः सकृपानिधे त्वं निरुन्धिरोगान् मरुदालयेश इति श्रीमन्नारायणीये सनकादीनां वैकुण्ठप्रवेशवर्णनं जयविजयशापवर्णनं हिरण्यकशिपु हिरण्याक्षोत्पत्तिवर्णनं चेति एकादशं दशकं समाप्तम्।
नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ द्वादशं दशकं वराहावतारवर्णनं भूम्युद्धरणवर्णनं च। स्वायम्भुवो मनुरधो जनसर्गशीलः दृष्ट्वा महीमसमये सलिले निमग्नाम् स्रष्टारमाप शरणं भवदङ्घ्रिसेवातुष्टाशयं मुनिजनैः सह सत्यलोके कष्टं प्रजा सृजति मय्यवनिर्निमग्ना स्थानं सरोजभव कल्पय तत्प्रजानाम् इत्येवमेष कथितो मनुना स्वयंभूः अम्भोरुहाक्ष तव पादयुगं व्यचिन्तीत् हा हा विभो जलमहन्यपिबं पुरस्तात् अद्यापि मज्जति मही किमहं करोमि इत्थं त्वदङ्घ्रियुगलं चरणं यतोऽस्य नासापुटात् समभवः शिशुकोलरूपी अङ्गुष्ठमात्रवपुरुत्पतितः पुरस्ताद् भूयोऽधकुम्भिसदृशः समजृम्भधास्त्वम् अभ्रे तथाविधमुदीक्ष्य भवन्तमुच्चैः विस्मेरतां विधिरगात् सहसूनुभुस्वैः कोऽसावचिन्त्य महिमा किटिरुद्धितो मे नासापुटात् किमु भवेदजिदस्य माया इद्धं विचिन्तयदि धातरि शैलमात्रः सद्यो भवन् किल जगर्जिद घोरघोरम् तन्ते निनादमुपकर्ण्य जनस्तपस्थाः सत्यस्थिताश्च मुनयो नुनुवुर्भवन्तम् तत्स्तोत्रहर्षुलमनाः परिणद्य भूयः तोयाशयं विपुलमूर्तिरवातरस्त्वम् ऊर्ध्वप्रसारि परिधूम्रविधूतरोमा प्रोत्क्षिप्तवालधिरवाङ्मुखघोरघोणः तूर्णप्रदीर्णजलदः परिघूर्णदक्ष्णा स्तोतॄन्मुनीन् शिशिरयन्नवतेरिधत्वम् अन्तर्जलं तदनु सङ्कुलनक्रचक्रं भ्राम्यत्तिमिङ्गिलकुलं कलुषोर्मिमालम् आविश्य भीषणरवेण रसातलस्थान् आकम्बयन् वसुमतीमगवेशयस्त्वम् दृष्ट्वा ददैत्यहतकेन रसातलान्ते संवेशितां झटिति कूटकिटिर्विभो त्वम् आपातुकानविगणय्य दंष्ट्राङ्गुरेण वसुधामदधासलीलम् अभ्युद्धरन्नधरां दशनाग्रलग्नमुस्ताङ्गुराङ्गित इवाधिकपीवरात्मा उद्धूतघोरसलिला जलधेरुदञ्जन् क्रीडावराह वपुरीश्वर पाहि रोगात् इति श्रीमन्नारायणीये वराहावतारवर्णनं भूम्युद्धरणवर्णनं चेति द्वादशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ त्रयोदशं दशकं हिरण्याक्षवधवर्णनम्
हिरण्याक्षं तावद्वरदभवदन्वेषणपरं चरन्तं सांवर्ते वयसि निजजङ्घापरिमिते भवद्भक्तो गत्वा कपटपडुधीर्नारदमुनिः शनैरुचे नन्दन् दनुजमभिनिन्दं स्तव बलम् समायावी विष्णुर्हरदि भवदीयां वसुमतीं प्रभो कष्टं कष्टं किमिदमिति तेनाभिगदितः नदन् क्वासौ क्वासाविधि स मुनिना दर्शितपथः भवन्तं सम्प्राबद्धरणिधरमुद्यन्तमुदकात् अहो आरण्योऽयं मृग इति हसन्तं बहुतरैः दुरुक्तैर्विध्यन्तन् दिदि सुदमवज्ञाय भगवन् महीन्द्रिष्ट्वा दंष्ट्रा शिरसि चकितां स्वेन महसा पयोधावाधाय प्रसभमुदयुङ्क्ता मृधविधौ गदापाणौ दैत्ये त्वमपि हि गृहीतोन्नतगदः नियुद्धेन क्रीडन् खटखटरवोत्कृष्टवियता रणालोकौत्सुक्यान्मिलति सुरसङ्घे द्रुतममुं निरुन्ध्यासन्ध्यातः प्रथममिति धात्रा जगदिशे गदोन्मर्दे तस्मिंस्तव खलु गदायान्दिति भुवः गदाघाताद् भूमौ झटिति पतितायामहह भोः मृदुस्मेरास्यस्त्वन्दनुजकुलनिर्मूलनचणं महाचक्रं स्मृत्वा करभुवि दधानोरुरुचिषे ततः शूलङ्कालप्रतिमरुषि दैत्ये विसृजति त्वयिच्छिन्दत्येन करकलितचक्रप्रहरणात् समारुष्टो मुष्ट्या स खलु विदुदंस्त्वां समतनोद् गलन्माये मायास्त्वयि किल जगन्मोहनगरीः भवच्चक्रज्योतिष्कणलवनिपातेन विधुते ततो मायाचक्रे विततघनरोषान्धमनसं गरिष्ठाभिर्मुष्टिप्रहृतिभिरभिघ्नन्दमसुरं स्वबान्धाङ्गुष्ठेन श्रवणपदमूले निरवधिः महाकायः सोऽयं चरणपादप्रमथितः गलद्रक्तो वक्त्रादपतदृशिभिः श्लाघितहतिः तदा त्वामुद्दामप्रमदभरविद्योतिहृदयाः मुनीन्द्रासान्द्राभिस्तुतिभिरनुवन्नध्वरतनुम् त्वचिच्छन्दो रोमस्वमपि कुशगणश्चक्षुषि घृतं चतुर्होतारोऽङ्घ्रौ सृगभिवदने चोदर इडा ग्रहाजिह्वायान्ते परपुरुषकर्णे च चमसाः विभो सोमो वीर्यं वरदगलदेशेऽप्युपसदः मुनीन्द्रैरित्यादिस्तवनमुखरैर्मोदितमनाः महीयस्या मूर्त्या विमलतरकीर्त्या च विलसन् स्वधिष्ण्यं सम्प्राप्तः सुखरसविहारी मधुरिपो निरुन्ध्यारोगं मे सकलमपि वातालयपते इति श्रीमन्नारायणीये हिरण्याक्षवधवर्णनं नाम त्रयोदशकं समाप्तम्।
नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ चतुर्दशं दशकं कपिलोपाख्यानम्। समनुस्मृततावकाङ्घ्रियुग्मः समनुः पङ्कजसम्भवाङ्गजन्मा निजमन्तरमन्तरायहीनं चरितन्ते कथयन् सुखन्निनाय। समये खलु तत्र कर्दमाख्यः द्रुहिणच्छाय भवस्तदीयवाचा धृतसर्गरसो निसर्गरम्यं भगवंस्त्वामयुतं समासिषेवे। गरुडोपरि कालमेघकम्रं विलसत्केलिरसरोजपाणिपद्मं हसितोल्लसिताननौ विभो त्वं वपुराविष्कुरुषोऽस्म कर्दमाय। स्तुवते पुलकावृताय तस्मै मनुपुत्रीन्दयितान्नवापि पुत्रीः कपिलं च सुतं स्वमेव पश्चात् स्वगतिं चाप्यनुगृह्य निर्गतो भूः। समनुष्यतरूपया महिष्या गुणवत्या सुतया च देवहूत्या भवदीरितनारदोपदिष्टः समगात् कर्दममागतिप्रतीक्षम्। मनुनोपहृतां च देवहूतिं तरुणीरत्नमवाप्य कर्दमोऽसौ भवदर्चननिर्वृतोऽपि तस्यां दृढशुश्रूषणया दधौ प्रसादम्। स पुनस्त्वदुपासनप्रभावाद् दयिता कामकृते कृते विमाने वनिताकुलसङ्कुलो नवात्मा व्यहरद्देवपदेषु देवहूत्या। शतवर्षमधव्यतीत्य सोऽयं नवकन्या समवाप्य धन्यरूपाः वनयानसमुद्यतोऽपि कान्ता हितकृत्वज्जननोत्सुकोऽन्यवात्सीत्। निजभर्तृगिरा भवन्निषेवा निरतायामधदेवदेवहूत्यां कपिलस्त्वमजायधा जनानां प्रथयिष्यन् परमात्मतत्त्वविद्याम्। वनमेयुषि कर्दमे प्रसन्ने मतसर्वस्वमुपादिशन् जनन्यै कपिलात्मकवायुमन्दिरेश त्वरितं त्वं परिपाहि मां गदौघात्। इति श्रीमन्नारायणीये कपिलोपाख्यानं नाम चतुर्दशं दशकं समाप्तम्। नारायणाखिलगुरो भगवन्नमस्ते। नारायणाखिलगुरो भगवन्नमस्ते। अथ पञ्चदशं दशकं कपिलोपदेशः। मतिरिह गुणसक्ता बन्धकृत्तेष्वसक्ता त्वमृतकृदुपरुन्धे भक्तियोगस्तु सक्तिं महदनुगमलभ्या भक्तिरेवात्र साध्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः। प्रकृतिमहदहङ्काराश्च मात्राश्च भूतान्यपि हृदविदसाक्षी पूरुषः पञ्चविंशः।
इति विदितविभागो मुच्यते सौ प्रकृत्या कपिलतनुरिति त्वं देवहूत्यै न्यगादीः प्रकृतिगतगुणौघैर्नाज्यते पूरुषोऽयं यदि तु सजति तस्यान् तद्गुणास्तं भजेरन् मदनुभजनतत्त्वालोचनैः साप्यपेयात् कपिलतनुरिति त्वं देवहूत्यै न्यगादीः विमलमतिरुपात्तैरासनाद्यैर्मदङ्गं गरुडसमधिरूढं दिव्यभूषायुधाङ्गम् रुचितुलिततमालं शीलयेतानुवेलं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः मम गुणगणलीला कर्णनैकीर्तनाद्यैः मयि सुरसरिदोषप्रख्यचित्तानुवृत्तिः भवति परमभक्तिः सा हि मृत्योर्विजेत्री कपिलतनुरिति त्वं देवहूत्यै न्यगादीः अहह बहुलहिंसा सञ्चितार्थैः कुटुम्बम् प्रतिदिनमनुपुष्णन् स्त्रीजितो बाललाली विशति हि गृहसक्तो यातनां मय्यभक्तः कपिलतनुरिति त्वं देवहूत्यै न्यगादीः युवतिजठरखिन्नो जातबोधोऽप्यकाण्डे प्रसवगलितबोधः पीडयोल्लङ्घ्य बाल्यम् पुनरपि पदमुह्यत्येव तारुण्यकाले कपिलतनुरिति त्वं देवहूत्यै न्यगादीः पितृसुरगणयाजी धार्मिको यो गृहस्थः स च निपतति काले दक्षिणाधोपगामी मयि निहितमकामं कर्म तूदक्पदार्थं कपिलतनुरिति त्वं देवहूत्यै न्यगादीः इति सुविदितवेद्यां हे देवहूतिं कृतनुतिमनुगृह्य त्वं गतो योगिसङ्घैः विमलमतिरधासौ भक्तियोगेन मुक्ता त्वमपि जनहितार्थं वर्तसे प्रागुदीच्याम् परम किमु बहुक्त्या त्वत्पदाम्भोजभक्तिं सकलभयविनेत्रीं सर्वकामोपनेत्रीं वदसि खलु दृढन्तं तद्विधूयामयान्मे गुरुपवनपुरेश त्वय्युपाधत्स्वभक्तिम् इति श्रीमन्नारायणीये कपिलोपदेशं नाम पञ्चदशं दशकं समाप्तम् नारायणाखिलगुरो भगवन्नमस्ते नारायणाखिलगुरो भगवन्नमस्ते।